आदौ हैरण्यगर्भीं तनुमविकलजीवात्मिकामास्थितस्त्वं जीवत्वं प्राप्य माया गुणगणखचितो वर्तसे विश्वयोने। तत्रोद्वृद्धेन सत्त्वेन तु गुणयुगलं भक्तिभावं गतेन चित्वा सत्त्वं च हित्वा पुनरनुपहितो वर्तिता हे त्वमेव। सत्त्वोन्मेषात् कदाचित् खलु विषयरसे दोषबोधेऽपि भूमन् भूयोऽप्येषु प्रवृत्तिः सतमतिरजसि प्रोद्भते दुर्निवारम्। चित्तं तावद्गुणाश्च ग्रथितमिह मितस्तानि सर्वाणि रोद्धुं तुर्ये त्वय्येकभक्तिः भवान् हंसरूपी नगादीत्। सन्ति श्रेयांसि भूयांसपि रुचिविदया कर्मिणां निर्मितानि शूद्रानन्दाश्च शान्तां बहुविगतया कृष्णतेभ्यो भवेयुः। त्वं चाचक्याथ सख्ये ननु महिततमां श्रेयसां भक्तिमेकां त्वद्भक्त्यानन्दतुल्यः खलु विषयजुषां सम्मदः केन वा स्यात्। त्वद्भक्त्या तुष्टबुद्धेः सुखमिह चरतो विच्युताशस्य चाशाः सर्वासु सौख्यमय्यः सलिलकुहरगस्येव तोयैकमय्यः। सोऽयं खल्विन्द्रलोकं कमलजभवनं योगसिद्धिश्च हृद्याः नाकाङ्क्षत्येतदास्तां स्वयमनुपतिते मोक्षसौख्येऽप्यनीहः। त्वद्भक्तो बाध्यमानोऽपि च विषयरसैरिन्द्रियाशान्तिहेतोः भक्तैवाक्रम्यमाणैः पुनरपि खलु तैर्दुर्लभैर्नाभिजय्यहम्। सप्तार्चिद्रीपितार्चिद्दहति किल यत भूरिदारु प्रपञ्चम् त्वद्भक्त्योघे तथैव प्रदहति दुरितं दुर्मदक्ष्वेन्द्रियाणाम्। चित्तार्दीभावमुच्चैव पुषि च पुलकं हर्षबाष्पं च हित्वा चित्तं शुध्येत् कथं वा किमु बहु तपसा विद्यया वीतभक्तेः। त्वद्गाता स्वादसिद्धाञ्जन सततमरीमृज्यमानोऽयमात्मा चक्षुर्वत्तत्त्वसूक्ष्मं भजति न तु तथाभ्यस्तया तर्ककोट्यां। ध्यानन्ते शीलयेयं समतनुसुखबद्धासनो नासिकाग्रन् यस्ताक्षपूरकार्जैर्जितपवनपत चित्तपद्मं तवाञ्चम्। ऊर्ध्वाग्रं भावयित्वा रविविदुषिकिनः संविचिन्त्योपरिष्टात् तत्रस्तं भावये त्वां सजलजलधरः श्यामलं कोमलाङ्गम्। आनीलश्लष्णकेशं ज्वलितमकरसत्कुण्डलं मन्दहासं सन्ध्यार्धं कौस्तुभश्री परिगतवनमालोरुहाराभिरामम्। श्रीवत्साङ्कं सुबाहुं मृदुलसदुदरं काञ्चनच्छायचेलं चारुस्निग्धोरुमम्भोरुह ललितपदं भावयेऽहं भवन्तम्। सर्वाङ्गेष्वङ्गरङ्गत्कुतुकमति मुहुर्धारयन्नीशचित्तं तत्राप्येकत्र युञ्जे वदनसरसिजे सुन्दरे मन्दहासे। तत्रालीनं तु चेतः परमसुखचिदद्वैतरूपे वितन्वन् नन्युन्यन्नो चिन्तयेयं मुहुरिति समुपारूढयोगो भवेयुम्। इत्थं त्वध्यानयोगे सति पुनरणिमाद्यश्च संसिध्यय स्वाहा। दूरश्रुत्यादयोऽपि ह्यहमहमिकया सम्पतेयोर्मुरारे। त्वत्सम्प्राप्तो विलम्भावहमखिलमिदं नाद्रिये कामयेऽहं त्वामेवानन्दपूर्णं पवनपुरपते पाहि मां सर्वतापात्। त्वामेवानन्दपूर्णं पवनपुरपते पाहि मां सर्वतापात्।